आद्या विद्या हृद्गता निर्गतासीत् विद्या हृद्या हृद्गता त्वत्प्रसादात् सेवे नित्यं श्रीकरं त्वत्पदाब्जं भावे मुक्तेर्भाजनं राजमौले दूरीकृतानि दुरितानि दुरक्षराणि दौर्भाग्यदुःखदुरहङ्कृति दुर्वचांसि सारं त्वदीयचरितं नितरां पिबन्तं गौरीश मामिह समुद्धर सत्कटाक्षैः सोमकलाधरमौलौ कोमलघनकन्धरे महामहसि स्वामिनि गिरिजानाथे मामकहृदयं निरन्तरं रमताम् सारसनाते नयने तावेव करौ स एव कृतकृत्यः यायेयौ यो भर्गं वदति क्षेते सदा च तः स्मरति अतिमृदुलौ मम चरणौ अतिकठिनं ते मनो भवानीश इति विचिकित्सां सन्त्यज शिव कथमासीद्गिरौ तथा वेशः धैर्याङ्कुशेन निभृतं रभसादाकृष्य भक्तिशृङ्खलया पुरहरचरणालानि हृदयमदेभं बधानचिद्यन्त्रैः प्रचरत्यभितः प्रगल्भवृत्या मदवानेश मनः करीगरीयान् परिगृह्य नयेन भक्तिरज्वा परमस्थाणुपदं दृढं नयामुम् सर्वालङ्कारयुक्तां सरलपदयुतां साधुवृत्तां सुवर्णां सद्भिः संस्तूयमानां सरसगुणयुतां लक्षितां लक्षणाढ्याम् उद्यद्भूषा विशेषाम् उपगतविनयां द्योतमानार्थरेखां कल्याणीं देवगौरीप्रिय मम कविता कन्यकां त्वं गृहाण इदं ते युक्तं वा परमशिवकारुण्यजलधे गतौ तिर्यग्रूपं तव पदशिरोदर्शनधिया हरिब्रह्माणौ तौ दिवि भुवि चरन्तौ श्रमयुतौ कथं शम्भो स्वामिन् कथय मम वेद्योऽसि पुरतः स्तोत्रेणालमहं प्रवच्मि नमृषा देवा विरिञ्चादयः स्तुत्यानां गणना प्रसङ्गसमये त्वामग्रगण्यं विदुः माहात्म्याग्रविचारणप्रकरणे धानातुषस्तोमवत् धूतास्त्वां विदुरुत्तमोत्तमफलं शम्भो भवत्सेवकाः शम्भो भवत्सेवकाः शम्भो भवत्सेवकाः
इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ शिवानन्दलहरी सम्पूर्ण